ओम श्री गुरुभ्यो नमः। हरि ओम। ओम नेत्राज्ञः मर्यागेश्वराय स्वाहा, हरये स्वाहा, भगवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, चंद्रष्टाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, गोक्षिताय नमः, नरसिंहाय नमः, अष्टाय नमः, जनार्दनाय नमः, गोविंदाय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्ण परब्रह्मणे नमः। उत्तिष्ठतवर्णिताः ये देवं बालकाः ये तेषां विरोधेन ब्रह्मकर्म समारभे ओम ओम वाह ओम स्वाहा ओम महामञ्जनः ओम तपः ओम सत्यमूलच्छविरेण्यं भर्गवदेवस्य धीमहि धियो यो नः प्रचोदयात् ओम ज्योतिरसमदं ब्रह्म वैभवस्वं श्री भगवदाग्नेय भक्तितीर्थं शिवे सर्वने द्वितीयमूर्ते श्री महाविष्णुराज्ञेय षोडशमास्याद्य ब्रह्मः द्वितीयवराज्ये श्वेतवराहकल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योः मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकं चन्द्रमानेन श्रीपवनामसंवत्सरे शुभपक्षे शुभदौ शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं वा विशेषण विशिष्टायाम् अस्यां शुभदौ श्रीमानस्य गोत्रस्य नन्दस्य गौतमसगोत्रस्य गोपालाचार्यनन्दस्य सत्यवती नन्दस्य यामिनी नन्दस्य धामिनी नन्दस्य धर्मकुटुम्बानां गौतमसगोत्रस्य मणिरामाचार्यनन्दस्य लक्ष्मीनामधेयस्य लक्ष्मीनरसिंहनामधेयस्य धर्मकुटुम्बानां गौतमसगोत्रस्य कृष्णमाचार्यनन्दस्य सूर्यमणिनन्दस्य ईश्वरनन्दस्य साई हेमन्तनन्दस्य धर्मकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनन्दस्य कल्याणीनन्दस्य अक्षरलक्ष्मीनन्दस्य ऋतिकानन्दस्य धर्मकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनन्दस्य कल्याणीनन्दस्य अक्षरलक्ष्मीनन्दस्य ऋतिकानन्दस्य धर्मकुटुम्बानां सनातनगोत्रस्य अशोकचार्यनन्दस्य लक्ष्मीबाईनन्दस्य संतोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य धर्मकुटुम्बानां उत्तरगोत्रस्य अशोकचार्यनन्दस्य रूपालीनन्दस्य कौशिकनन्दस्य तुलजानन्दस्य धर्मकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनन्दस्य विशालीनन्दस्य धर्मकुटुम्बानां पालकगोत्रस्य वेङ्कटरमणानन्दस्य श्रीदेवीनन्दस्य सायनाथनन्दस्य सायनाथनन्दस्य धर्मकुटुम्बानां सरदारगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य कृष्णासायनन्दस्य धर्मकुटुम्बानां पालकगोत्रस्य कृष्णारिनन्दस्य उमानन्दस्य साईकृष्णरिनन्दस्य धर्मकुटुम्बानां एकनाथगोत्रस्य शरच्चन्द्रायणसुप्रियानन्दस्य भगवान् रेड्डनन्दस्य शोभानन्दस्य धर्मकुटुम्बानां गुरुनाथगोत्रस्य अश्वत्थरेड्डनन्दस्य मनीषानन्दस्य नरसिंहरेड्डनन्दस्य इंदुमतीनामधेयस्य धर्मकुटुम्बानां चाक्यायनगोत्रस्य श्रीधरानन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य श्रवन्तीनन्दस्य सहस्रनन्दस्य धर्मकुटुम्बानां कश्यपगोत्रस्य मुकेश जयनन्दस्य स्वामीनामधेयस्य विकासनामधेयस्य अभिषेकनामधेयस्य धर्मकुटुम्बानां चैतन्यगोत्रस्य महिपालनन्दस्य मंजुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानामधेयस्य सहकुटुम्बानां सौरभ्यगोत्रस्य मनोचार्यनन्दस्य सुजातानामधेयस्य कृष्णानन्दस्य बालाजी वेङ्कटनामधेयस्य सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनामधेयस्य सहकुटुम्बानां अभवनसगोत्रस्य वंशीकृष्णानन्दस्य हिमजानन्दस्य सहकुटुम्बानां वैद्युतमहाश्वतस्य उदयकुमारनन्दस्य कल्याणीनन्दस्य विष्णुवार्तिकानन्दस्य हिमन्तसूर्यानन्दस्य धर्मकुटुम्बानां विवृतगोत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवनन्दस्य धर्मकुटुम्बानां अक्षतगोत्रस्य भानुशङ्करनायकनन्दस्य अनितानायकनन्दस्य सहकुटुम्बानां विवृतबालगोत्रस्य मल्लेशनामधेयस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनन्दस्य धर्मकुटुम्बानां विपालगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरमणस्य श्यामलानामधेयस्य सहकुटुम्बानां क्षणगोत्रस्य नरेशनन्दस्य नागरानीनन्दस्य मनीश्वरनन्दस्य साहित्यनन्दस्य मल्लेशनन्दस्य मनन्मानामधेयस्य धर्मकुटुम्बानां
वैडिपालवत्रस्य वैडिपालवत्रस्य बाबुरावनस्य शिवकुमारनस्य कृष्णकरणस्य विनयकार्तिकानस्य दीप्तिमार्जनस्य कियानस्य रोहितानस्य सागरमानं पद्मनैलवत्रस्य शिवप्रसादनस्य स्वातिनस्य सौर्यतेजनस्य सुब्बारानस्य वेंकटरमणनस्य धर्मब्रह्मणं वैदिवारवत्रस्य सत्यनारायणस्य चंद्रकलानस्य अनंतकुमारनस्य सुनीतानस्य सहस्रनस्य लक्ष्मीनस्य सहब्रह्मणं यादववत्रस्य मोहन रेड्डिनस्य वाणीनामस्य ऋषिकेश रेड्डिनस्य धर्मब्रह्मणं शेखरनालवत्रस्य वेणुगोपाल रेड्डिनस्य उमादेवनस्य हर्षवर्धन रेड्डिनस्य हरिवर्धन रेड्डिनस्य धर्मब्रह्मणं भारद्वाजवत्रस्य हरिरामनामस्य शेषनामस्य वेंकट श्रीकान्तनामस्य सागरब्रह्मणं गौडैनवत्रस्य नरेन्द्रगौडनामस्य अनितानंद शशिधरगौडनामस्य सतीशनामस्य आदित्यगौडनामस्य गृगनामस्य विनय कुमार वर्णनस्य अवंतिकानामस्य धर्मब्रह्मणं कौंडिन्यवत्रस्य श्रीधरगौडनामस्य राधिकानामस्य सौम्यनामस्य जयसाईगौडनामस्य श्राव्यनामस्य सहब्रह्मणं कौंडिन्यवत्रस्य नागभूषणगौडनामस्य स्वरूपिणामस्य साई तेजगौडनामस्य संगीतानामस्य सहब्रह्मणं जगदावनवत्रस्य वेंकटरमणमूर्तिनामस्य अरुणानन्दस्य फल्गुनीनामस्य सहब्रह्मणं रामानुजवत्रस्य संदीपनामस्य श्रावणीनामस्य श्रेयांसाईनामस्य सहब्रह्मणं भास्करनामस्य नागराजनामस्य श्रीलतानामस्य शिवकुमारनामस्य आकाशनामस्य सहब्रह्मणं रविकुलवत्रस्य चंद्रमौलिनामस्य बबलादेवीनामस्य पृथ्वीनामस्य सुष्मानामस्य निर्वीनामस्य धर्मब्रह्मणं नागस्यवत्रस्य शान्तिस्वरूपपात्रनामस्य प्रभाजीनामस्य अज्ञाननामस्य सहब्रह्मणं मिथुनकुलवत्रस्य ईश्वररावनामस्य सत्यवतीनामस्य लोकेशनामस्य अंजितानामस्य गुरुचरनामस्य मिहिरानामस्य किशोरनामस्य श्रीलतानामस्य किशोरनामस्य श्रीलतानामस्य निखिलानामस्य निकितानामस्य गान्धीनामस्य नीतूनामस्य मिथिश्रीनामस्य धर्मब्रह्मणं आत्रेयवत्रस्य सूर्यनारायणवत्रस्य कमलश्रीनामस्य धर्मब्रह्मणं कौंडिन्यवत्रस्य गंगराजनामस्य सीतानामस्य ऋत्विकनामस्य सायरक्षितानामस्य धर्मब्रह्मणं जलकटवत्रस्य वनकुमारनामस्य पद्मावती किरणमयनामस्य सान्वीनामस्य धर्मब्रह्मणं दक्षिणमानवत्रस्य शंकरनामस्य लक्ष्मीदेवीनामस्य मनोहरनामस्य वाणतेजनामस्य मिहिरानामस्य गौरवनामस्य धर्मब्रह्मणं मार्कण्डेयवत्रस्य रामनामस्य सुवर्णनामस्य संहितानामस्य सरितानामस्य सहब्रह्मणं वार्धरशिवत्रस्य सांबशिवदीपकनामस्य शैलजानामस्य श्राव्यनामस्य श्रुतिनामस्य प्रभादेवीनामस्य धर्मब्रह्मणं वार्धरशिवत्रस्य सांबशिवदीपकनामस्य शैलजानामस्य श्राव्यनामस्य श्रुतिनामस्य प्रभादेवीनामस्य धर्मब्रह्मणं वसिष्ठमहर्षिवर्यस्य सायुधेशनामस्य श्रावणीनामस्य श्रीकान्तनामस्य सहब्रह्मणं मार्कण्डेयवत्रस्य राममोहन रावनामस्य रेणुकानामस्य साईवीक्षनामस्य प्रीतिनामस्य सहब्रह्मणं चन्द्रकुलवत्रस्य सन्तोषकुमारनामस्य रजितानामस्य वेंकटरमणनामस्य सहब्रह्मणं गौतमदेवस्य पट्टाभिरामाचार्यनामस्य माधवीनामस्य धर्मब्रह्मणं
भागवतस्य रविचन्द्रनामस्य रामाखिलनामस्य धर्मप्रमाणमात्रस्य एयम् अक्षनामस्य लक्ष्मी दिव्यानामस्य लक्ष्मी प्रज्ञानामस्य धर्मप्रमाणं जगदानन्दस्य वेंकटरमणमूर्तिनामस्य रमणानन्दस्य कल्पनानन्दस्य धर्मप्रमाणं रामानुजस्य संदीपनामस्य स्वामीनामस्य श्रेयांशनामस्य धर्मप्रमाणं भास्करब्रह्मशिवस्य नागराजनामस्य श्रीलतानामस्य शिवकुमारनामस्य आकांक्षानामस्य धर्मप्रमाणं रविकुलवत्तस्य चन्द्रमौलिनामस्य वल्लदेवीनामस्य पृथ्वीनामस्य सुष्मानामस्य निर्वीनामस्य धर्मप्रमाणं नागस्य शांति स्वरूपात्रामस्य प्रवादिनामस्य अजानामस्य धर्मप्रमाणं आत्रेयवर्तस्य सूर्यनारायणमुद्रामस्य कमलश्रीनामस्य धर्मप्रमाणं कौण्डिन्यवर्तस्य काङ्गराजनामस्य सीतानामस्य ऋतुनामस्य सायरक्षितानामस्य धर्मप्रमाणं जयगढ़वर्तस्य वनकुमारनामस्य पद्मावतीनामस्य कन्मयनामस्य शान्तिनामस्य धर्मप्रमाणं दक्षिणमहावर्तस्य शङ्करनामस्य लक्ष्मीदेवीनामस्य मनोहरनामस्य भारतजनामस्य मीरानामस्य गौतमनामस्य धर्मप्रमाणं वार्कणेयवर्तस्य अच्युतरामानामस्य सुवर्णानामस्य संगीतानामस्य चरितानामस्य सर्वप्रमाणं भारतवर्तस्य साम्बशिवदीपनामस्य शैलजानामस्य श्राव्यानामस्य श्रुतिनामस्य प्रभादेवीनामस्य धर्मप्रमाणं प्रतिष्ठमहाशिववर्तस्य साई दिनेशनामस्य श्रावणीनामस्य श्रीखानामस्य धर्मप्रमाणं मार्कंडेश्वरस्य राममोहन दानामस्य रेणुकानामस्य साई कृष्णानामस्य प्रीतिनामस्य धर्मप्रमाणं चन्द्रगुरुवर्तस्य संतोष कुमार नामस्य रजितानामस्य वेंकटरमणानामस्य धर्मप्रमाणं गौतमवर्तस्य पठाभि रामाचार्यनामस्य माधवीनामस्य धर्मप्रमाणं भारतवर्तस्य रविचन्द्रनामस्य रामाखिलनामस्य धर्मप्रमाणं आत्रेयवर्तस्य एयम् अक्षनामस्य लक्ष्मी दिव्यानामस्य लक्ष्मी प्रज्ञानामस्य धर्मप्रमाणं तिरुवल्लुवर्तस्य रवीन्द्रनाथनामस्य सुभाषनामस्य विनायकनामस्य कार्तिकनामस्य रामकुमारनामस्य महालक्ष्मीनामस्य धर्मप्रमाणं कैसवरेश्वरस्य अभिषेकनामस्य धर्मप्रमाणं कैसवरेश्वरस्य प्रवीणकुमारनामस्य उमानामस्य ऋत्विकनामस्य मानसीनामस्य धर्मप्रमाणं सरोजिनी भागनामस्य भाग्यनामस्य श्रीनिवासनामस्य कवितानामस्य सिद्धार्थनामस्य सहस्रनामस्य धर्मप्रमाणं सोमराजवर्तस्य इंदिराबाईनामस्य मोहन शिवकुमारनामस्य श्रुतिनामस्य अभिषेकनामस्य धर्मप्रमाणं पुलिवर्तस्य राजेन्द्रनामस्य निर्मलानामस्य नितीशनामस्य गणेशनामस्य धर्मप्रमाणं पुरस्तावर्तस्य अभिषेकनामस्य रेणुकानामस्य अभित्रिनामस्य रेयांशनामस्य धर्मप्रमाणं भारतवर्तस्य तत्वशानामस्य उमानामस्य विनायकनामस्य धर्मप्रमाणं वसुदेवीवर्तस्य अशोककुमारनामस्य शारदानामस्य हरेशनामस्य विक्टोरियानामस्य दियानामस्य स्निग्धानामस्य धर्मप्रमाणं पाण्डववर्तस्य बालकृष्णनामस्य मंजुलानामस्य निरजनामस्य तेजस्वीनामस्य मेधस्वीनामस्य देवांशनामस्य धर्मप्रमाणं वडकरेश्वरस्य सत्यवतीदेवीनामस्य फणिकुमारनामस्य श्रीगौरीनामस्य निष्कानामस्य अर्जुनामस्य पार्थसारथनामस्य रमेशवादिनामस्य श्रीरामनामस्य धर्मप्रमाणं सुन्दरवर्तस्य ध्यानविद्यानामस्य वरलक्ष्मीनामस्य वाणीशान्तानामस्य नवरत्नयादवनामस्य धर्मप्रमाणं वरमालावर्तस्य रोशननामस्य इन्दुनामस्य अक्षितानामस्य निष्ठानामस्य धर्मप्रमाणं कर्णवरवर्तस्य साईकिरणनामस्य प्रतिभानामस्य षण्मुखनन्दनामस्य धर्मप्रमाणं भारतवर्तस्य बालानामस्य संजयराजीनामस्य ऐश्वर्यानामस्य हर्षितानामस्य कार्तिकेयनामस्य धर्मप्रमाणं चमरेश्वरस्य शंकरानामस्य शोभाराणीनामस्य शिवकुमारनामस्य राधिकानामस्य गायत्रीनामस्य महेशनामस्य श्रियानामस्य धर्मप्रमाणं कौण्डिन्यवर्तस्य श्रियानामस्य धर्मप्रमाणं कौण्डिन्यवर्तस्य जयरामनामस्य राजीनामस्य अरुणकुमारनामस्य सीतानामस्य हर्षवर्धनामस्य धर्मप्रमाणं
चंद्रबालवत्रस्य हरिप्रसादजनस्य ज्योतिनामदेस्य विजयेन्द्रप्रसादजनस्य विनयप्रसादजनस्य धर्मकुमार परशुरामवत्रस्य जयकुमारनामदेस्य लता देवीनामदेस्य आर्यनामदेस्य धर्मकुमार गौंडैकवत्रस्य वासवनामदेस्य काव्यनामदेस्य प्रणवीनामदेस्य यशस्वीनामदेस्य धर्मकुमार मारुतवत्रस्य हनुमन्तरामामदेस्य लक्ष्मीनामदेस्य आर्तानामदेस्य स्वातिनामदेस्य लक्ष्मीनामदेस्य आदित्यनामदेस्य धर्मकुमारं मनोहरनामदेस्य कोटेश्वररामामदेस्य शेषकुमारनामदेस्य वेंकटसायीनामदेस्य हर्षितानामदेस्य धर्मकुमारं అలాగేవत्रस्य सोमयनामदेस्य रूपादेवीनामदेस्य शरण्यनामदेस्य लितेशनामदेस्य लितेशनामदेस्य धर्मकुमारं शिवभद्रस्य साईनामदेस्य हेमलतानामदेस्य शैलजानामदेस्य पद्मनामदेस्य धर्मकुमारं उदरपालवत्र सुधाकर निधन सर्वजनामदेस्य वंशी कृष्णनामदेस्य हरिविद्यानामदेस्य स्वरा देवीनामदेस्य मयूखनामदेस्य धर्मकुमारं कर्पूरवत्रस्य वनकुमारेण सुषमानामदेस्य संख्यानामदेस्य मदनमोहननामदेस्य गोलक्ष्मीदेवीनामदेस्य धर्मकुमारं कर्पूरवत्रस्य वनकुमारेण सुषमानामदेस्य संख्यानामदेस्य मदनमोहननामदेस्य गोलक्ष्मीदेवीनामदेस्य धर्मकुमारं कौंडिन्यवत्रस्य दिनचक्र गौनामदेस्य राजेश्वरीनामदेस्य हर्षवर्धन गौनामदेस्य धर्मकुमारं सनातनवत्रस्य सिद्धार्थनामदेस्य प्रियदर्शिनामदेस्य शोभाराणीनामदेस्य धर्मकुमारं मोदनवत्रस्य रामगोपालनामदेस्य श्रावणीनामदेस्य गोवर्धननामदेस्य विजयलक्ष्मीनामदेस्य धर्मकुमारं वासुदेवस्य वेणुगोपालनामदेस्य वाणीश्रीनामदेस्य विजयनामदेस्य प्रत्युषनामदेस्य धर्मकुमारं कोमलवत्रस्य अक्षरामदेस्य पद्मनामदेस्य राजेश श्रीनामदेस्य नम्रतानामदेस्य धर्मकुमारं चंद्रबालवत्रस्य रविशंकरनामदेस्य रजनीनामदेस्य उमामहेश्वरनामदेस्य विजयलक्ष्मीनामदेस्य धर्मकुमारं वसिष्ठपुत्रस्य विश्वनाथ रवीन्द्रनामदेस्य निर्मलानामदेस्य अभिजितनामदेस्य धर्मकुमारं आरद्वत्सपुत्रस्य मधुनारायणनामदेस्य निखिलानामदेस्य धर्मकुमारं काशवत्रस्य रमादेवीनामदेस्य मनोदयनामदेस्य सूर्यरावनामदेस्य धर्मकुमारं कौंडिन्यवत्रस्य श्रीहरिहरभास्कर कोल्लापुरशर्मानामदेस्य मीनाक्षी देवीनामदेस्य तेजस्विनीनामदेस्य धर्मकुमारं टङ्कबलवत्रस्य सप्तशेट्टीनामदेस्य उदयश्रीनामदेस्य आञ्जनेयनामदेस्य प्रजापतिनामदेस्य धर्मकुमारं कौंडिन्यवत्रस्य वासुदेवनामदेस्य साई ज्योतिनामदेस्य दीपारायण गौणामदेस्य दक्षिणामदेस्य साहित्यनामदेस्य धर्मकुमारं दक्षिणामदेस्य सावित्रीनामदेस्य धर्मकुमारं చేంజ్ తీసుకోండి చేంజ్ తీసుకోండి ఇవి పెట్టేసి చిల్లర తీసుకో ओम धन्यवादस्य भवानी अयान दानम्मा इयो మనకి कोमलवत्रस्य अक्षरामदेस्य पद्मनामदेस्य राजेश्वरीनामदेस्य अमृतानामदेस्य धर्मकुमारं अमृतानामदेस्य धर्मकुमारं धर्मवत्रस्य रविशंकरनामदेस्य रजनीनामदेस्य उमामहेश्वरनामदेस्य विजयलक्ष्मीनामदेस्य धर्मकुमारं వెండి చెంపండి వెండి చెంపు ఇంకేమన్నా చెప్పారా ఆ.
తెచ్చారు అక్కడ పూలు తెచ్చారు పూలు అక్కడ వేస్తారంట విశ్వనాథ రవీంద్రనాథస్య నిర్మలానందస్య అభిజిత్నాథస్య సహకుటుంబానాం భారద్వాజపుత్రస్య మధునారాయణానందస్య నిఖిలానందస్య సహకుటుంబానాం కాశ్యపసుపుత్రస్య రామాదేవినాథస్య మహోదయానందస్య సూర్యానందస్య సహకుటుంబానాం कौंडिन्यपुत्रस्य श्रीहरिहर भास्कर पल्लवदर्शनमानस्य मीनाक्षी देवीनाथस्य तेजस्विनाथस्य सहस्रनाथ नगरपुरस्य संतोषेनाथस्य सुस्मिनाथस्य हंसितवेदानस्य प्रचय देवीनाथस्य धर्ममान कौंडिन्यपुत्रस्य वासुदेव गौरनाथस्य सायुज्योतिनाथस्य दीपांशुनाथस्य दक्षिणानाथस्य सावित्रीनाथस्य धर्ममान मनोबलवतस्य वीरप्रवीणजयनस्य चैतन्यानन्दस्य आरुषानन्दस्य निर्माणानन्दस्य सहकुटुम्बानां जगभद्रस्य सत्यकुमारस्य स्टेल्लानन्दस्य सूर्यकुमारस्य कार्तिकेयनान्दस्य सहकुटुम्बानां गौरववर्धस्य फणिकुमारस्य सौजन्यानन्दस्य वेङ्कटनारायणस्य सहकुटुम्बानां सूर्यकुमारस्य राजेन्द्रनान्दस्य श्रेयकानन्दस्य शिवरामकृष्णप्रसादनान्दस्य बालाजी प्रसादनान्दस्य कलापतिनामदेस्य धर्मकुमारं धनदेवदस्य वीरवेङ्कटसत्यनारायणनान्दस्य वादिनान्दस्य सूर्यधर्मानन्दस्य लक्ष्मीज्योतिनान्दस्य अयानान्दस्य विजयनान्दस्य धर्मकुमारं विष्णुवर्धस्य वेङ्कटसोमराजनान्दस्य शिल्पानन्दस्य रीनानन्दस्य अर्जुनानन्दस्य दियानामदेस्य अर्जुनामदेस्य धर्मकुमारं श्रीवत्सलभद्रस्य जगन्मोहनदानन्दस्य भावनानन्दस्य साई मानसानन्दस्य भारतीनामदेस्य धर्मकुमारं राजनाभद्रस्य श्री कल्याणानन्दस्य सुधाराजनान्दस्य श्रीकृष्णनामदेस्य धर्मकुमारं जयनाभद्रस्य अश्वत्थनामदेस्य पावनीनामदेस्य टीनारेड्डिनामदेस्य रेयानामदेस्य धर्मकुमारं कोणारभद्रस्य दुर्गाप्रसादनान्दस्य सुब्बलक्ष्मीनान्दस्य यशवंत वेङ्कट साईकुमारान्दस्य शामिका गौरीप्रियानान्दस्य धर्मकुमारं शामिका गौरीप्रियानान्दस्य धर्मकुमारं सुवर्णसुभद्रस्य अग्निमित्यानान्दस्य शोभनान्दस्य आरुषनान्दस्य ज्ञानेश्वरनान्दस्य रत्नमालानामदेस्य धर्मकुमारं परिविभद्रस्य अरुणकुमारान्दस्य बबुतानन्दस्य गुणाद्यानन्दस्य गुणवर्धनानन्दस्य परिविभद्रस्य अनिलकुमारान्दस्य सत्यानन्दस्य श्रीविशानन्दस्य समाचिकानन्दस्य धर्मकुमारं शिवंशिकानन्दस्य चन्द्रकलानन्दस्य धर्मकुमारं सर्ववज्रस्य मोहनरेड्डिनान्दस्य वाणीनान्दस्य ऋषिकेशनान्दस्य धर्मकुमारं ऋषिकेशनान्दस्य धर्मकुमारं चलुवरवज्रस्य मोहनरेड्डिनान्दस्य सुचितानन्दस्य श्री रमणेशनान्दस्य श्री लक्ष्मणानन्दस्य राजारेड्डिनान्दस्य धर्मकुमारं कमलवज्रस्य रंगे गौणान्दस्य मनोहरानन्दस्य साईराम गौणान्दस्य तुलसीनान्दस्य धर्मकुमारं श्रीचक्रवज्रस्य वेङ्कटगुजर कार्तिकनान्दस्य अजयनान्दस्य महालक्ष्मी साईन्द्रनान्दस्य श्रीनिवास रावणान्दस्य सत्यवतीनान्दस्य धर्मकुमारं प्रवीणवज्रस्य राजेन्द्रनान्दस्य अंजनानन्दस्य कृष्णानन्दस्य गंगानन्दस्य श्रीकांतानन्दस्य मधुनानन्दस्य ज्योत्सानन्दस्य सर्वकुमारं हरिरामवज्रस्य राधाकृष्णानन्दस्य उमाकानन्दस्य दीपकनान्दस्य वैशालीनान्दस्य वेङ्कटरामनान्दस्य लीलानामदेस्य धर्मकुमारं पशुपतिवज्रस्य श्रीकांतानन्दस्य मणिनान्दस्य ज्योत्सानन्दस्य लीलानान्दस्य
सहस्रनाम भगवते श्रीकांतास्य ममतानामस्य श्रेयानामस्य मुकुन्दामस्य राजानामस्य दयाब्रह्मणं कौण्डिन्यवतस्य श्रीनिवासाचार्यस्य कृष्णकुमारानामस्य ऋषिकेशानामस्य श्रीलक्ष्मीनामस्य सहस्रनाम वेंकटवतस्य चंद्रशेखरनामस्य माधुरीनामस्य साई कृष्णरेड्डिनामस्य वज्रमानामस्य सहस्रनाम पार्वतीवतस्य पुण्डरीनामस्य देवलतानामस्य सिद्धार्थराजनामस्य भार्गवीनामस्य चारुभाषिणामस्य सूर्यतेजनामस्य धर्मब्रह्मणः कौण्डिन्यवतस्य श्रीधरगौणामस्य रजितानामस्य अश्वत्थनामस्य कर्णेन धर्मब्रह्मणः यदुचन्द्रवतस्य प्रभाकररेड्डिनामस्य वाण्यश्रीनामस्य नागईश्वरीनामस्य सहस्रनाम कौण्डिन्यवतस्य विवेकानन्दस्य पद्मावतीनामस्य चिन्मयानन्दस्य शान्तिनामस्य अनन्तनामस्य बालमहेश्वरानन्दस्य धर्मब्रह्मणः कौण्डिन्यवतस्य नरसिंहानन्दस्य सुमित्रानन्दस्य लक्ष्मीपतिनामस्य गीतानामस्य वेदानामस्य आराध्यनामस्य धर्मब्रह्मणः पुलिगोलवतस्य गल्ला वेंकटेश्वरनामस्य वेंकटरत्ननामस्य रमेशनामस्य सहब्रह्मणः सनातनवतस्य श्रीनिवासनामस्य पूर्णिमानामस्य रामनामस्य रम्यश्रीनामस्य सहब्रह्मणः बलिचन्द्रवतस्य वेंकटेश्वरनामस्य लक्ष्मीनामस्य वेंकटस आई चैतन्यनामस्य सहब्रह्मणः गुरुवतस्य विजयकुमारनामस्य नागलक्ष्मीनामस्य संतोष कुमार नामस्य अमृषा नामस्य सान्वी नामस्य श्रेया नामस्य साई किरण नामस्य प्रभा देवी नामस्य भारत राजेश्वरी धर्मब्रह्मणः मोरगोत्रस्य श्रेयानन्दस्य साई किरणनामस्य राजेश्वरी नामस्य धर्मब्रह्मणः कुंटकवतस्य नागराजनामस्य कृष्णवेणीनामस्य विनीतानामस्य अच्युतानामस्य धर्मानन्दनामस्य धर्मब्रह्मणः गिरिराजवतस्य श्रीनिवासनामस्य लक्ष्मीनामस्य भाद्रनामस्य प्रातःनामस्य धर्मब्रह्मणः कौण्डिन्यवतस्य सुमेधानामस्य श्रीकलानामस्य धीरजनामस्य सज्जनानामस्य धर्मब्रह्मणः सज्जनानामस्य धर्मब्रह्मणः विजयगोपालनामस्य लक्ष्मीकुमारनामस्य शरत्चन्द्रनामस्य लास्यानामस्य सिद्धार्थ जयचन्द्रनामस्य धर्मब्रह्मणः सुतेन्द्रदेवतस्य नागभूषणामस्य ललितानामस्य वीरनामस्य सुमाक्षनामस्य आश्रितनामस्य अमीशनामस्य आद्यानामस्य अयानशनामस्य धर्मब्रह्मणः वेदवतस्य कुमारनामस्य प्रशान्तिनामस्य विदुरकुमारनामस्य वेंकटरमणनामस्य आनन्दधर्मनामस्य सहब्रह्मणः संगमभद्रस्य मधुसूदननामस्य पद्मावतीनामस्य हरिकृष्णहरिप्रसादनामस्य मञ्जुलानामस्य ज्ञानश्रीनामस्य सिद्धप्रकाशनामस्य ज्योत्स्नप्रियानामस्य देवजनामस्य धर्मब्रह्मणः भैरववतस्य महेन्द्रनामस्य लिंगारेड्डिनामस्य मधुमतीनामस्य विजयभास्करनामस्य हरिप्रियानामस्य सर्वेरेड्डिनामस्य मध्वेरेड्डिनामस्य सहब्रह्मणः मेषनामस्य किरणकुमारनामस्य माधवीनामस्य चिन्मयनामस्य लिंगनामस्य सुभद्रनामस्य सहब्रह्मणः भारतवतस्य लिंगनामस्य लावण्यनामस्य संजनानामस्य मणिहासनामस्य सहब्रह्मणः चण्डेश्वरवतस्य विवेकानन्दनामस्य लीलावतीनामस्य विक्रान्तनामस्य अग्निनामस्य मानसीनामस्य हर्षनामस्य सहब्रह्मणः तरागवतस्य शेखरनामस्य ललितनामस्य दीक्षानामस्य धर्मब्रह्मणः कपिलमहर्षिवतस्य
राजेश्वरीनन्दस्य पुष्पानन्दस्य अभिषेकनन्दस्य श्रुतिप्रियानन्दस्य सहकुटुम्बानां कपिल महर्षि आद्रेशगोत्रस्य वेङ्कटगोपालकृष्णमहोदयस्य सत्यपालनाक्षत्रस्य वेङ्कटसूर्य अक्षरांशुपालनस्य लीला हरिप्रियानन्दस्य सहकुटुम्बानां कपिल महर्षिगोत्रस्य राजेश्वरीनन्दस्य पुष्पानन्दस्य अभिषेकनन्दस्य श्रुतिप्रियानन्दस्य सहकुटुम्बानां वार्गम्यगोत्रस्य श्रीनिवासनन्दस्य अनतिनन्दस्य रश्मिकानन्दस्य निधीशानन्दस्य ऋषिकानन्दस्य धर्ममानं भारतवर्षगोत्रस्य विद्यानन्दस्य धर्ममानं कौण्डिन्यगोत्रस्य पट्टाभि रामारामस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यानन्दस्य रामनन्दस्य धनकुटुम्बानां जयचन्द्रगोत्रस्य नरसय्यानन्दस्य ललितानन्दस्य वरुणकुमारनन्दस्य तरुणनन्दस्य वन्दनानन्दस्य सहकुटुम्बानां कोटगोत्रस्य नरसिंहविजयनन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य मतानन्दस्य गीताश्रीनन्दस्य राघुनन्दस्य चन्द्रहाश्रीनन्दस्य सहकुटुम्बानां गार्ग्यगोत्रस्य सत्यरविनन्दस्य रविनन्दस्य भास्करनन्दस्य सहकुटुम्बानां सौरालगोत्रस्य विश्वनाथनन्दस्य प्रताप्यादवनन्दस्य साधनयादवनन्दस्य श्रेयांशादवनन्दस्य विदीक्षानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरनन्दस्य अक्षितनन्दस्य आरुषनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य रविसारिनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य महत्नन्दस्य चतुसारिनन्दस्य लोकश्रीनन्दस्य अरुणनन्दस्य वेङ्कटानन्दस्य जयमानन्दस्य सहकुटुम्बानां कुङ्कुमगोत्रस्य तरुणकुमारनन्दस्य श्रीशनन्दस्य तस्विकानन्दस्य मनोजनन्दस्य मनीषनन्दस्य सहकुटुम्बानां कोणगोत्रस्य हरिनाथनन्दस्य परमेश्वरनन्दस्य हर्षितानन्दस्य लोहितश्री वेङ्कट अभिरामनन्दस्य सहकुटुम्बानां वैभावनन्दस्य कोटवीर वेङ्कटसत्यनारायणनन्दस्य कोट साईप्रसादनन्दस्य कोट वेङ्कट तेजनन्दस्य सहकुटुम्बानां नित्यगोत्रस्य नागेश्वर रामनन्दस्य शिवप्रकाशनन्दस्य सुजातानन्दस्य सहकुटुम्बानां चरुपमालगोत्रस्य सुदर्शन जोडिनन्दस्य मालतीरेड्डिनन्दस्य ऋषाद्रेड्डिनन्दस्य रिवांशरेड्डिनन्दस्य लक्ष्मणरेड्डिनन्दस्य कमलमानं सहकुटुम्बानां संस्कृतगोत्रस्य सरोजपाण्डनन्दस्य सुधीरकुमारनन्दस्य सुदर्शननन्दस्य ईशाननन्दस्य सहकुटुम्बानां वैष्णवगोत्रस्य हनुमन्तरामनन्दस्य विजयज्योतिनन्दस्य विनीतनन्दस्य मेघानन्दस्य साईलोहितं साईकृषिकानं सहकुटुम्बानां जलागपतिगोत्रस्य श्रीकान्तनन्दस्य राजनीनन्दस्य कामेश्वरनन्दस्य अर्जुननन्दस्य सहकुटुम्बानां मुण्डागोत्रस्य हरिकृष्ण सुधीष्णनन्दस्य सहकुटुम्बानां गोदगोत्रस्य नरसिंहनन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य लतानन्दस्य गीताश्रीनन्दस्य राघुनन्दस्य चन्द्रहासनन्दस्य सहकुटुम्बानां गौणेन्द्रगोत्रस्य देवगोत्रस्य देविकानन्दस्य अभिषेकनन्दस्य विश्वनाथगौणं सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहननन्दस्य अमितानन्दस्य विजयनन्दस्य सहकुटुम्बानां जयचन्द्रगोत्रस्य श्रीनिवासनन्दस्य कल्पनानन्दस्य सात्विकनन्दस्य बलरेड्डिनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इक्षितानन्दस्य जयरामनन्दं सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेश्वरनन्दस्य मंजुलानन्दस्य लक्ष्मीप्रसन्ननन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य वेङ्कटेश्वरनन्दस्य रमेणकलानन्दस्य अभिषेकनन्दस्य श्रीरामनन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य संजयनन्दस्य मुनिनन्दस्य विजयेश्वरनन्दस्य बालदेवस्य पुत्री नयनकानन्दस्य सहकुटुम्बानां श्रीचन्द्रगोत्रस्य शिवकृष्णानन्दस्य संज्ञानन्दस्य भावनानन्दस्य सहकुटुम्बानां पन्नगोत्रस्य नैकाल्यानन्दस्य दुर्गाम्बानन्दस्य जाह्नवीनन्दस्य हिरण्ययुगवंशीनन्दस्य सहकुटुम्बानां हरिदासगोत्रस्य सुब्रह्मण्यस्य श्रीनिवासनन्दस्य आनसूयानन्दस्य मानसानन्दस्य विष्णुकौशिकनन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य नक्षत्रानन्दस्य लतेश्वरीनन्दस्य नागश्रीनन्दस्य सूर्यश्रीनन्दस्य सहकुटुम्बानां अक्षत्रगोत्रस्य भानुशङ्करनन्दस्य अक्षत्रगोत्रस्य नागभूषणनन्दस्य लक्ष्मीनन्दस्य पुनीतनन्दस्य हरिनन्दस्य प्रत्यक्षानन्दस्य सहकुटुम्बानां काशीभद्रस्य सत्यनारायणनन्दस्य लक्ष्मी अन्नपूर्णानन्दस्य अखिलानन्दस्य वैष्णवीनन्दस्य विद्येश अनिलकुमारस्य सहकुटुम्बानां नागरगोत्रस्य सूर्यनारायण
विश्वामित्रवदस्य सत्यनारायणस्य देवभावनस्य निशान्तरानस्य अर्चनानस्य श्यामनस्य उर्मिलानस्य दीपिकानस्य रमणस्य नव्यवदस्य वेंकटेश्वरनस्य अजयकनं श्रीनिवासनस्य भवतानस्य दीनानस्य धर्मब्रह्मण शिवगोत्र सुधानस्य सिद्धानस्य शालिनस्य गीतानस्य विघ्नेश्वरनस्य धर्मब्रह्मण गार्गेवदस्य रामारामनस्य उमावतीनस्य श्रेष्ठस्य धर्मब्रह्मण अक्षरवदस्य सुब्रह्मण्यनामस्य पल्लवीनामस्य रम्य श्रीनामस्य साई चरणं सर्वब्रह्माणं वंशनिधिवदस्य नरसिंहनामस्य नवीनामस्य विजयकुमारनामस्य अक्षयकुमारनामस्य हेमन्तकुमारनामस्य सर्वब्रह्माणं सिद्धेश्वरवदस्य अशोकनामस्य प्रेमलतानामस्य रामनामस्य रमेशं सर्वब्रह्माणं सुनामवदस्य श्यामरामनामस्य निर्मलाकुमारीनामस्य दिवाकरनामस्य अनितरं सर्वब्रह्माणं उपरिवदस्य शिवशंकरनामस्य जोषणं साईशनामस्य अभिषेकान्यस्य लक्ष्मणां धर्मब्रह्मणं श्रीमद्भगवतस्य वेंकटकृष्णमूर्तिनामस्य विलावाणीनामस्य साक्षात्नामस्य लोकधनं धर्मब्रह्मणं प्रभवतस्य श्रीनिवासस्य दिव्यनामस्य वरदयनामस्य धर्मब्रह्मणं परमेश्वरवदस्य रमेशकुमारनामस्य सवर्णनामस्य कार्तिकनामस्य धर्मब्रह्मणं कौशलवदस्य साई बाबानामस्य विजयभट्टनामस्य ईश्वरनामस्य हेमानामस्य किशोरनामस्य धर्मब्रह्मणं श्री भगवदाज्ञावत्य लोकासन्यत्र देवी पञ्चदेवता गीतार्थकृष्य ओम श्री भगवदाज्ञा भवत्रेतर्दं प्रासंज्ञान्त्रि देवी पञ्चमदेवता पूजान्तिकरिष्य ओम ध्यानं महादेवे च विद्महे विष्णुपत्न्यं तन्नो लक्ष्मी प्रचोदयात् ओम ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि किचन में పంతులు గారు కంకణాలు దారం ఆనందాలు आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि पादयोः पादं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आसनदर्भ्यं दुर्गस्कमं शुद्ध आचन्द्रभ्यं श्रीमात्रे नमः वस्त्रार्थं पुष्पाणि समर्पयामि ओं श्रीमात्रे नमः श्रीमावेदार्थं महिलां समर्पयामि श्रीमात्रे नमः अलङ्करणार्थं समर्पयामि ओं श्रीमात्रे नमः मानवधर्मपत्रस्य पूजाङ्गस्य ओं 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 प्रकृते नमः विकृते नमः विद्याय नमः शुद्धाय नमः विभूते नमः श्रद्धे नमः परमात्मिकाय नमः वाचाय नमः पद्माय नमः पद्माय नमः सुधे नमः स्वाहाय सुधाय नमः सुधाय नमः अन्याय नमः हिरण्मयाय नमः लक्ष्मे नमः नित्यपुष्टाय नमः विभावते नमः आदित्ये नमः दित्ये नमः दीप्त्याय नमः वसुधाय नमः वसुधारिणे नमः गमाय नमः कान्ताय नमः कामाक्षे नमः षोडशमवय नमः प्रभृताय नमः बुधये नमः अनगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः कृष्णाय नमः दारिद्र्यनाशिने नमः प्रतिवर्षाय नमः शान्ताय नमः महाजामराय नमः श्रिये नमः आश्चर्ये नमः विनोदाय नमः वराय नैष्ठने नमः वसुन्धराय नमः वराय नमः हरिण्ये नमः हेममालिन्ये नमः धनदान्ये कट्ये नमः चतये नमः श्रीणद्रम्याय नमः सर्ववेश्वरानन्दाय नमः वरलक्ष्मे नमः मधुप्रदाय नमः प्राकाराय नमः मंगलादेव्ये नमः विष्णुवाक्य सरस्वती नारायण नमः नरसिंह शिववर्ध वायुनोदय महाकाले नमः ब्रह्मा विष्णु दिवाकरं दिवाकरं भुवनेश्वरी नमः श्रीमात्रे नमः नारायणमलपत्र पूजा समर्पयामि शुभम् అక్కడే పైన धूमाग्राभ्यां साक्षात् देवं दर्शयामि
नैवेद्यम ओम भोर्भुव अस्वाह लक्ष्मणदेवं पर्वदेवस्महे यो यो नः प्रसुरस्तिर्दतेन परिशुनाय स्वाहानाय ज्ञानाय स्वाहानाय तांबूलार्धम अक्षदानरप्रिया मंगल नीराजनम मंत्रपुष्पम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवे च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् दुर्गात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् विधान सर्वविद्यानां मिश्र सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवमे अस्तु सदा शिवम वेदोक्त सुवर्ण दिव्य मंत्रपुष्प नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजा समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरीयत्पूजितं मया देवी परिपूर्णं यदस्तमया द्यावाहनादि षोडशोपचार पूजां समर्पयामि